जय सेवालाल तम దగ్గర 70 गोर बंजारा मतमार जाधव शिरू नायक निजामाबाद जिला मोसरा मंडल दुब्बा तांडा मोसरा 6 नंबर तांडेर में श्री जगदंबेवाडी सेवालाल महाराज मंदिर विग्रह प्रतिष्ठापना कार्यक्रम आज होम कार्यक्रम चाल रही आता दीदाड़े ती पूजा कंटिन्यू चाल रही होम मेर सवार परबाती 21 तारीख 10-11 बजे विग्रह प्रतिष्ठापना कार्यक्रम तो आता विग्रह प्रतिष्ठापना स्वरूप होम चाल रही राम राम जगदंबायाडीर अन सेवालाल महाराजेर मूर्ति फुलेम निवास कर मेलेच फुलेमा घालताणी सवार मेलेच चावळेमा फुलेर मायच सवार परबाती काढताना विग्रह प्रतिष्ठापना प्राण प्रतिष्ठा कार्यक्रम रच ಈ मोसरा 6 नंबर तांडा निजामाबाद उम्मडी मंत्रहीनम क्रियाहीनम भक्तिहीनम सुरेश्वरी यत्तोलितम मया देवी परिपूर्णम दातु मे
అనయా ధ్యానామోత్సవాలమూర్తి భవంతో మహంతో నందో నమస్కారం తీసుకొని బయట హోంకాడ కూర్చోండి. విష్ణు తస్మై నమః స్వాహా. ఓం విశ్వకర్మాశాం బది శోం దాసోస్మానవాదు తస్మై నమః స్వాహా. స్పర్శే ముద్వాహ ఓం గణానాం త్వా గణపతిం వామహే కవిం కవీనాం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రాహ్మణసుతః ఆనశృణ్వన్నోర్విశ్వేషాగుస్వాహా. ఓం గణానాం త్వా గణపతిం వామహే కవిం కవీనాం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రాహ్మణసుతః ఆనశృణ్వన్నోర్విశ్వేషాగుస్వాహా. ఓం గణానాం త్వా గణపతిం వామహే కవిం కవీనాం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రాహ్మణసుతః ఆనశృణ్వన్నోర్విశ్వేషాగుస్వాహా. ఓం గణానాం త్వా గణపతిం వామహే కవిం కవీనాం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రాహ్మణసుతః ఆనశృణ్వన్నోర్విశ్వేషాగుస్వాహా. నెయ్యి ఉందా? వరవసనం మే విశ్వానయ స్వాహా. सर्वधर्म्ये विषमाणे विषमाणे स्वाहा. ओम श्रीं ह्रीं क्लीं ग्लौं गंगणपतये वरवरद सर्वधर्म्ये विषमाणे विषमाणे स्वाहा. ओम श्रीं ह्रीं क्लीं ग्लौं गंगणपतये वरवरद सर्वधर्म्ये विषमाणे विषमाणे स्वाहा. ओम श्रीं ह्रीं क्लीं ग्लौं गंगणपतये वरवरद सर्वधर्म्ये विषमाणे विषमाणे स्वाहा. ओम श्रीं ह्रीं क्लीं ग्लौं गंगणपतये वरवरद सर्वधर्म्ये विषमाणे विषमाणे स्वाहा. ओम श्रीं ह्रीं क्लीं ग्लौं गंगणपतये वरवरद सर्वधर्म्ये विषमाणे विषमाणे स्वाहा. ओम श्रीं ह्रीं क्लीं ग्लौं गंगणपतये वरवरद सर्वधर्म्ये विषमाणे विषमाणे स्वाहा. ओम श्रीं ह्रीं क्लीं ग्लौं गंगणपतये वरवरद सर्वधर्म्ये विषमाणे विषमाणे स्वाहा. ओम श्रीं ह्रीं क्लीं ग्लौं गंगणपतये वरवरद सर्वधर्म्ये विषमाणे विषमाणे स्वाहा. ఓం ఐం హ్రీం క్లీం చాముండావిచ్చే ఓం గ్లం హోం క్లీం జం జః జ్వాలయ జ్వాలయ జ్వల ప్రచుర్జః ఐం హ్రీం క్లీం చాముండావిచ్చే లంసం లంసం స్వాహా. ఓం ఐం హ్రీం క్లీం చాముండావిచ్చే ఓం గ్లం హోం క్లీం జం జః జ్వాలయ జ్వాలయ జ్వల ప్రచుర్జః ఐం హ్రీం క్లీం చాముండావిచ్చే లంసం లంసం స్వాహా. ఓం ఐం హ్రీం క్లీం చాముండావిచ్చే ఓం గ్లం హోం క్లీం జం జః జ్వాలయ జ్వాలయ జ్వల ప్రచుర్జః ఐం హ్రీం క్లీం చాముండావిచ్చే లంసం లంసం స్వాహా. ఓం చండే
उद्योग दैत्यानां दैत्यानां राधे स्वाहा अद्यतनवयसुध्यायते जनुदाः सम्भूणां जगरस्येन ब्रह्मसमुदा स्वाहा कोटिवीर्यां सुदानां विलानवैः इदं कुलां दोपुराणां दक्षिणमाभ्या स्वाहा गमयौरामौर्या कालकेशासुराः युद्धयानं विज्ञानम् अध्ययानविदामा स्वाहा प्रत्यक्षाप्याद्रोदेव शुम्भो वेदात्मनः अयन्तं चण्डिका मैं दिख रहा है दादी से हाँ ठीक है घंटानां घोरनिवामुखाः देवधैनोचिनम् देवसुन्दरे गोपाव्याजातृष्टम् आयातमनोदयमावेदमनिदा स्वाहा ब्रह्मेव विष्णूनां तदेन्द्रस्य शक्तयाः देवविष्णुर्दशचण्डिकायुः स्वाहा यस्य देवचित्रोपं तदा भूषणवाहनम् तत्र यदा अतिन्दरसेव्यायोगमने स्वाहा संयुक्तायव अनग्रे साक्षसूत्रकमण्डलोः अयतावरम नित्य ब्रह्मणी क्रियते स्वाहा महेश्वरी विष आरूढा दिशूलावरदारिणी महाहिमालय अप्राप्ता चन्द्ररेखाविभूषणा स्वाहा होमायस्ता च मयूरावरवाहना योद्वाव्यं दैत्यन्तिका गुहरूपिणी स्वाहा तदैष्णवी दृष्टिर्घोरसंवृताः शङ्करकार्याचार्या कर्गाजौ स्वाहा यज्ञवारावतुलं रूपं यबिपदो हरिं विक्रमापितोक्ता वाराविदेवं स्वाहा नासमिसंवत्तापदयं सुम्भवो ब्राह्मणक्षेणं सन्तति स्वाहा वज्रसामैन्द्रिगजरोधागमृताः प्राप्तोदयनायदास्तस्रमपि स्वाहा उदवृतास्तायशक्तिभिः हस्तादेवेन भवन्ते स्वाहा ॐ ततोदेवीनाथमिश्रान्तबीजनाः चण्डिकाकृत्पुण्याशोदारामदने स्वाहा तथाः दुर्विज्ञानैवानिदाः भूतत्वं उच्च भगवान् वाशम्भयोः स्वाहा पुरुषं मञ्चाधनादुर्विदोः एजानदास्ते तृतीयं स्वाहा त्रैलोकन्द्रवदां देवदन्तविर्भुजाः यूयं प्रेतः पातालं विदित्य स्वाहा बलावलेवद्वन्द्विकांक्षिणाः रागत्यं रत्नित्यं रक्षणाविदे स्वाहा यदुनिष्ठदौत्येनं दया देवशिवस्वयं यदुलोकस्यं दयवाक्यादुदा स्वाहा तो देव्या शत्पाण्मातुराः अवर्षभूता ऐक्यलिक्ताः स्वाहा प्रथमेवाग्राकस्तुभिः वर्षासमस्तेन देवान्द्रिया स्वाहा अथा समेधायावांशुलक्रुवागम् इतयाप्तेन सर्वोक्तिभिः स्वाहा तत्राकाले शूलबालागाधनम् राष्ट्रांशोदीनिम् उर्वन्ति वक्षुतः स्वाहा कमण्डलाक्षेण वीर्यन्तोषुधाः ब्रह्मैकोऽप्येनं योजयन् सरस्वती स्वाहा महेश्वरशूलेन वाक्येन वैष्णवी दैत्यानाकोपेदायक्तानुबोधा स्वाहा ऐन्द्रिकनिर्वासेन पुरुषो दैत्यदानभा वेदानमुख्यां मुद्रोर्भिनौ स्वाहा कुण्डप्रहरादित्यस्तानुष्ठादक्षरक्षदाः वरामुर्गच्छन्ते सर्वदारदाः स्वाहा नगरुद्वादराच्यां यां वक्ष्यन्महासुराम् नाथमिषाराजो नाभोजकम्बरः स्वाहा चण्डाटः प्रेषवज्ञ विभूषिताः वेदव्यां दितं साक्षन्द्रावदाः स्वाहा इति मातृगणं वृद्धं मार्जयन्त महासुराम् दृष्ट्वा विवर्धेव स्वाहा फलायपरां दृष्ट्वा दैत्यामादिरावृताम् योजनोद्येनक्तवृद्धरावदाः स्वाहा सप्तविन्दुरिना भूमोदितस्यैरदाः समुत्पत्तिधेन्यां महासुराः स्वाहा
दुर्गा देवी संयरणं प्रपद्ये सुरसरसे नमः स्वाहा चामुण्डायै नमः भक्तेत्तं वारयामव्यो अस्मान् दुर्गानिश्वाहा भूतबुद्धियोलानवरुविवादोगानायम्यो स्वाहा चामुण्डायै नमः भक्तेत्तं वारयामव्यो अस्मान् दुर्गानिश्वाहा भूतबुद्धियोलानवरुविवादोगानायम्यो स्वाहा चामुण्डायै नमः विश्वाणो दुर्गाः जातवेदसन्दरुणाव धृतावृषेग्ने त्रिमुखा उनानो स्वागं भोज्यविदा तनूनां स्वाहा चामुण्डायै नमः योगावानमुग्रमनियोयमनुस्वाहादो तरपरजय दुर्गा विश्वाहा श्यामदेवतां दिग्ने स्वाहा चामुण्डायै नमः योगमेद्वाचो होदामस्ति स्वां च ज्ञानप्रिय स्वाभ्यं च भवान् स्वाहा चामुण्डायै नमः भुवनेश्वरी नित्यं दये स्वं दरेम नागसुगमगानो वैष्णवीनो मालिन्दं स्वाहा चामुण्डायै नमः जायना विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् स्वाहा चामुण्डायै नमः सर्वेण स्वाहा पद्मश्यामः ॐ सत्योयातम् भवे भवेनादि भवे भूष्वां भवद्भवाय स्वाहा ॐ सत्योजातं प्रपद्यामि सत्योजाताय वै नमो नमः भवे भवेनादि भवे भूष्वां भवद्भवाय स्वाहा ॐ सत्योजातं प्रपद्यामि सत्योजाताय वै नमो नमः भवे भवेनादि भवे भूष्वां भवद्भवाय स्वाहा ओम वामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमो रुद्राय नमो कालाय नमो कलविगणाय नमो भगाय नमो भगवनाय नमो सर्वभूतगणाय नमो मनोगणाय नमो स्वाहा ओम वामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमो रुद्राय नमो कालाय नमो कलविगणाय नमो भगवनाय नमो भगाय नमो भगप्रमणाय नमो सर्वभूतगणाय नमो मनोगणाय नमो स्वाहा ओम वामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमो रुद्राय नमो कालाय नमो कलविगणाय नमो भगवनाय नमो भगाय नमो भगप्रमणाय नमो सर्वगुणाय नमो मनोगणाय नमो स्वाहा सर्वेभ्यो घोरघोरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्तेऽस्तु लोकेभ्यः स्वाहा ओम घोरेभ्यो घोरघोरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्तेऽस्तु रुद्रोभ्यः स्वाहा ओम घोरेभ्यो घोरघोरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्तेऽस्तु रुद्रोभ्यः स्वाहा महे महादेवाय देमहे तन्नार्चः स्वाहा ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नार्चः प्रचोदयात् स्वाहा ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नार्चः प्रचोदयात् स्वाहा ओम ईश्वर सर्वगुणान् ब्रह्मादित्य ब्रह्म शिवाय अस्तु सदा शिवाय स्वाहा ओम ईशान्य सर्वज्ञान ईश्वर सर्वगुणान् ब्रह्मादित्य ब्रह्म शिवाय अस्तु सदा शिवाय स्वाहा ओम ईशान्य सर्वज्ञान ईश्वर सर्वगुणान् ब्रह्मादित्य ब्रह्म शिवाय अस्तु सदा शिवाय स्वाहा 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 देवस्वदासारीः ओम यज्ञवतां हरिणीं सुरंसुजां चन्द्रां धर्मीं लक्ष्मीं जातवेवाः स्वाहा चामुण्डायै नमः ब्रह्मा आवाह जातवे वक्ष्यावगामणीं तस्यां हिरण्यं विन्देयं गावश्यं पुरुषां स्वाहा चामुण्डायै नमः पूर्वां स्थिरा प्रबोधिनीं यं देवीं पुष्पये स्वाहा चामुण्डायै नमः पूर्वां स्थिरा प्रबोधिनीं यं देवीं पुष्पये धीरमाणयुगां स्वाहा चामुण्डायै नमः स्वां तो स्फुलामृण्यप्राकाराभाद्वां
इलन्ते गुप्तां दर्पयन्ते स्वाहा चामुण्डायाय नमः पद्मे तथा पद्मवर्णां तायोपुष्पे श्रियं स्वाहा चामुण्डायाय नमः चन्द्रां प्रभासां यथा विलन्तीं श्रियं लोके दृष्टावतारां स्वाहा चामुण्डायाय नमः तां पद्मिनीमीं चामहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां गुणे स्वाहा चामुण्डायाय नमः आदित्यवर्णे नवदोयादो वक्रक्षोरविवः तस्तफलादवशागं तु मायावन्तरायाश्च वाक्यलक्ष्मी स्वाहा चामुण्डायाय नमः वैतवां देवताकेतस्मैनाथः प्रादुर्भूतोऽस्मिराश्रयस्मिन् केतुमृन्दातमे स्वाहा चामुण्डायाय नमः वैतवां देवताकेतस्मैनाथः प्रादुर्भूतोऽस्मिराश्रयस्मिन् केतुमृन्दातमे स्वाहा चामुण्डायाय नमः श्रीमातवलां ज्येष्ठालक्ष्मीर्नाशयाम्यहम् अवधोऽत्विज्ञा सर्वाञ्जनमेघुणाः स्वाहा चामुण्डायाय नमः गन्धद्वारां तमुष्टाग्रीषिणीम् ईश्वरे गन्धर्वभूतानां तामोपेन्द्रियं स्वाहा चामुण्डायाय नमः मागकामागोदिं गाणक्यमसीमहि पशूनागं गौरवं नित्यामेश्वर्यायाम्यः स्वाहा चामुण्डायाय नमः वर्धमेषापूजामि सम्भवघट्टमा यं वासमे कुले मातरं वर्धमानीं स्वाहा चामुण्डायाय नमः आपसजन् सिद्धानि केदस्मे कुले जले मागम्यं वासे मे कुले स्वाहा चामुण्डायाय नमः ॐ वस्नेन्द्रे स्वाम्ये चामुण्डे वैवाहिताः अयं तत्रे शास्त्रं पुतानीं स्वाहा चामुण्डायाय नमः चन्द्रामभ्यां यक्रनिन्निष्टिपिङ्गलामुद्धानीं चन्द्राल्मी लक्ष्मीं जातयमावः स्वाहा चामुण्डायाय नमः स्वां स्वयं पत्रिधोर्णाभियमानीं सूर्याभर्मी लक्ष्मीं जातवेदो ममावः स्वाहा चामुण्डायाय नमः ताम् आवाह जातवेदोक्षमावहावणीं यस्यावृण्यं प्रमोदं गावो दासोऽस्वां विन्देयं पुरुषाहं स्वाहा चामुण्डायाय नमः प्रयतो भूत्वा जुहुदादातिमन्महम् यत्फलसंसाधेकान्तं जपे स्वाहा चामुण्डायाय नमः आन्दकटवच्चैवार्कसुस्ताः उषश्च पुत्रा स्वयं श्रीदेवी देवताः स्वाहा चामुण्डायाय नमः पद्मादने वद्मोरो वद्माक्षे वद्मसम्पदे ब्रह्माभ्यस्त्वद्वाचेनोक्षरवायं स्वाहा चामुण्डायाय नमः अश्वनाय च गोदाय नादाय भागने रम्यविदां देवी चक्रगामान्ते स्वाहा चामुण्डायाय नमः पुत्रोदरं दान्यं मस्तश्वाजा विगोदम् अजानोऽस्मादाश्वनगोतमां स्वाहा चामुण्डायाय नमः चन्द्रावालक्ष्मीशानां सूर्यापां द्रियमीश्वरीं भूयागण्डापां श्रीमहालक्ष्मीपास्मै स्वाहा चामुण्डायाय नमः धनमध्यन्तरं वायुर्धनं सूर्योधनं वसुः रवीन्द्रस्तुतवर्णं धनमश्रुते स्वाहा चामुण्डायाय नमः वनिते सोम्योत्तः सोमं सोमिनोक्यं तथा सोमिनः स्वाहा चामुण्डायाय नमः नक्कुलमास्तरीन्द्रलोपूर्ण शुभामति वदोतुपुण्यानां भक्तानां श्रीसोक्तं जपेतदा स्वाहा चामुण्डायाय नमः वर्षन्तु देवां रेदिवो विप्रस्तुतः रोहं सर्वबीजान्य ब्रह्मदिशोनिः स्वाहा चामुण्डायाय नमः पद्मप्रिये पद्मिनी पद्मस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विश्वमणोगोलिदत्तावत्तमैसनिदस्त्वा स्वाहा चामुण्डायाय नमः या सात्मायताक्षी गम्भीरत्नाश्रवणामस्वत्वस्वादीयाः लक्ष्मीदेवी स्वामिदाय मुकुम्बैः नित्यं सावतासोदरेन्द्रमान्तरिक्ता स्वाहा चामुण्डायाय नमः लक्ष्मीं चेदमुदाम्यां श्रीरङ्गदामेश्वरे वाङ्कुरां श्रीमन्मन्दकटाकदेव ब्रह्मेरङ्गाधरां त्वां देवनिवेदनं देवगतप्रियां स्वाहा चामुण्डायाय नमः लक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मी चाकन्ना स्वाहा चामुण्डायाय नमः वराङ्कुशोविद्यङ्करेयं देवास्तां वार्धं देतं जिमुम्बां जगदीश्वरीं तां स्वाहा चामुण्डायाय नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वाणतारके हिरण्यगर्भके देवी नारायणोऽस्तुते स्वाहा चामुण्डायाय नमः महादेव्ये विश्वते देवी तन्नो लक्ष्मीचोदया स्वाहा चामुण्डायाय नमः ॐ ऐं ह्रीं क्लीं चामुण्डाच्ये ॐ क्लं हूं क्लीं जुं सः ज्वालय ज्वालय ज्वलद्रवजुषः ऐं ह्रीं क्लीं चामुण्डाच्ये क्लं तु नंशं वट् स्वाहा चामुण्डायाय नमः ॐ ऐं ह्रीं क्लीं चामुण्डाच्ये ॐ क्लं हूं क्लीं जुं सः ज्वालय ज्वालय ज्वलद्रवजुषः
अयं ह्रीं क्लीं चामुण्डाक्षे ह्लंसं ह्लंसं स्वाहा चामुण्डायाय नमः अयं ह्रीं क्लीं चामुण्डाक्षे ॐ ग्लं हूं क्लीं जुं सः ज्वालये ज्वालये ज्वलज्वलज्वलः अयं ह्रीं क्लीं चामुण्डाक्षे ह्लंसं ह्लंसं स्वाहा चामुण्डायाय नमः ॐ परिशें स्वाहा उदयन्य स्वाहा उदयन्य स्वाहा सस्यन्य स्वाहा देवस्य विदप्रासादेः ॐ ययिमा विश्वामानिश्वरभूता स्वाविदाः वायुरक्षराहत्राविषाय स्वाहा चामुण्डायाय नमः ॐ वृक्षावारम्भो भूमिश्वर्मयोनिक्षि स्वाहा बाहुभ्यां धनुजं प्रद्यावद्विजनैकेव स्वाहा चामुण्डायाय नमः यत्कृर्मविष्णवस्देविष्णं स्वाहा चामुण्डायाय नमः वैष्णवसाक्षं देवी स्वाहा चामुण्डायाय नमः चामुण्डायाय नमः चामुण्डायाय नमः चामुण्डायाय स्वाहा